त्रिया वृद्धियज्ञः अथो रक्षसामपहति अन्तरितकुं रक्षोऽन्तरिताराधयैत्याह रक्षसामन्तरिहिति पुरोडाशं वा अधिश्रितकुं रक्षागस्य जिघागुं सन् दिविनाको नामाग्नेरक्षोः स एवास्माद्रक्षागस्य पाहन् देवस्त्वा सविताश्रपयद्वित्याह सवितृप्रसूत एवैनग्गुश्रपयति परिशिष्ठे अधिनाक इत्याह रक्षसामपहति अग्निस्ते तनुवम्मातिधागित्याह नतिदाहाय अग्ने हव्यगुं रक्षस्वेत्याह गुप्ती अभिदहन्तश्रपयते दिवाचं विसृजते यज्ञमेव हवीगुष्यभिव्याहृत्य प्रतनुते पुरोरुषमविदाहाय श्रुत्यैकरोति मस्तिष्को वै पुरोडाशः तय्यन्नाभिवासयेतु आविर्मस्तिष्कस्यात् अभिवासयति तस्माद्गुहामस्तिष्कः भस्मनाभिवासयति तस्मान्महगुंसेनास्थिछन्नं वेदेनाभिवासयति तस्मात् केशैः शिरश्छन्नम् अखलति भावुको भवति य एवं वेद पशोर्वै प्रतिमा पुरोडाशः सनायजुष्कमभिवास्यः प्रतेव स्यात् ईश्वराय जमानस्य पशवः प्रमेतोः सम्ब्रह्मणा पृच्छस्वेत्याह प्राणा वै ब्रह्मा प्राणाः पशवः प्राणैरेवास्मै सम्पृणक्ति यजमानो वै पुरोडाशः प्रजा पशवः पुरीशं यदेवमभिवासयति यजमानमेव प्रजया पशुभिः समर्थयति देवा वै हविर्भृत्वा ब्रुवन् कस्मिन् मृदं रक्ष्यामः इति सोऽग्निरब्रवीत् मयि तनोः सन्निधध्वम् अहं वस्तञ्जनयिष्यामि यस्मिन् रक्ष्यध्वैति ते देवा अग्नौ तनोः सन्न्यदधत तस्मादाहुः अग्निः सर्वा देवता इति सोऽङ्गारेणापः अभ्यपातयतु तत एकतो जायत सद्वितीयमभ्यपातयतु ततो द्वितो जायत सतृतीयमभ्यपातयतु ततस्त्रितो जायत यदभ्यो जायत तदाप्यानामाप्यत्वं यदात्मभ्यो जायन्त तदात्मीयानामात्म्यत्वं ते देवा आप्येष्वमृजत आप्या अमृजत सूर्या आभ्युदिते सूर्या आभ्युदितः सूर्याभिनिमृक्ते सूर्याभिनिमृक्तः कुनखिनि कुनखी श्यावदति श्यावदन्नग्रदिधिषु अग्रदिधिषुः परिवित्ते परिवित्तो वीरहणे वीरः ब्रह्महणे तद्ब्रह्महणन्नात्यच्यवत अन्तर्वेदिनि न यत्यवरुद्धि उल्मुकेनाभिगृह्णाति श्रुतत्वाय श्रुतकामा इव हि देवाः देवस्य त्वा सवितुः प्रसव इति स्फ्यमादत्ते प्रसूति अश्विनोर्बाहुभ्यामित्याह अश्विनौ हि देवानामध्वर्यु आस्तां पूष्णो हस्ताभ्यामित्याहयति आदद इन्द्रस्य बाहुरस्य दक्षिण इत्याह इन्द्रियमेव यजमाने दधाति सहस्रभृष्टिः शततेजा इत्याह रूपमेवासीतन्महिमानं व्याजष्टे वायुरसि दिग्मतेजा इत्याह तेजो वै वायुः तेज एवास्मिन् दधाति ईशाद्वै नामासुर आसीत् सोऽबिभेद् यज्ञेन मा देवा अभिभविष्यन्तीति स पृथिवीमभ्यवमेत् सा मेध्याभवत् अथो यदिन्द्रो वृत्रमहन् तस्य लोहितं पृथिवीमनुव्यधावत् सा मेध्याभवत् पृथिवीदेव यजनीत्याह मेध्यामेवैनां देवयजनीं करोति ओषध्यास्तिषमित्याह ओषधीनामहिगुंसायै व्रजङ्गच्छगोस्थानमित्याह छन्दागुंसि वै व्रजो गोस्थानः छन्दागुस्येवास्मै व्रजङ्गोस्थानं करोति परिषदु देव्यौरित्याह वृष्टिर्वैद्यौः वृष्टिमेवावरुन्धे बधानदेव सवितुः परमस्यां परावतीत्याह वौवावपुरुषौ यञ्चैव द्वेष्टि यश्चैनं द्वेष्टि रमस्या परावतिशतेन पाशैः योऽस्मान् वेष्टियञ्च वयन् विष्मस्तमतो मामोगित्याहानिमृत्यै अररुर्वै नामासुर आसीत् स पृथिव्यां वं लुप्तोषयत् तं देवा अपहतोरुः पृथिव्या इति पृथिव्या अपाघ्नन् भ्रातृव्यो वा अररुः अपहतोरुः पृथिव्या इति यदाह भ्रातृव्यमेव पृथिव्या अपहन्ति मन्यन्त दिवं वा अयमितः पदिष्यतीति तमररुस्ते दिवं मास्कादिति दिवः पर्यबाधन्त भ्रातृव्यो वा अररुः अररुस्ते दिवं मास्कानिति यदाह भ्रातृव्यमेव दिवः परिबाधते स्तम्भयजुर्हरति पृथिव्या एव भ्रातृव्यमपहन्ति द्वितीयगुं हरति अन्तरिक्षादेवैनमपहन्ति तृतीयगुं हरति दिव एवैनमपहन्ति तूष्णीं चतुर्थगुं हरति अपरिमिता देवैनमपहन्ति असुराणां वा इयमग्र आसीत् यावदासीनः परापश्यति
तावद्देवानां ते देवा अब्रुवन् नस्त्वेव नो स्यामपीति क्यन्नो दास्यथेति यावत् स्वयं परिगृह्णीथेति ते वसवस्त्वेति दक्षिणतः पर्यगृह्णन् रुद्रास्त्वेति पश्चात् आदित्यास्त्वेत्युत्तरतः तेऽग्निना प्राञ्चोजयन् वसुभिर्दक्षिणा रुद्रैः प्रत्यञ्चः आदित्यैरुदञ्चः यस्यैवं विदुषो वेदिं परिगृह्णन्ति भवत्यात्मना परा आस्य भ्रातृव्यो भवति देवस्य सवितुः स वैत्याः प्रसूति कर्म कृण्वन्ति वेधसैत्याः पृथिव्यै मेध्यं च व्युदक्रामतां प्राचीनमुदीचीनं मेध्यं प्रतीचीनं दक्षिणामेध्यं प्राचीमुदीचीं प्रवणां करोति मेध्यामेवैनां देवयजनीं करोति प्राञ्जौ वेद्युपुंसावुन्नयति आहवनीयस्य परिगृहीत्यै गार्हवत्यस्य परिगृहीत्यै अथो मिथुनत्वायाम् उद्भन्ति यदेवास्या अमेध्यं तदपहन्ति उद्भन्ति तस्मादोषधयः परा भवन्ति मूलं छिनत्ति भ्रातृव्यस्यैव मूलं छिनत्ति मूलं वा अतितिष्ठद्रक्षागस्य नोत्पिबते यद्धस्तेन छिन्द्यात् कुनखिनीः प्रजा स्युः स्फ्येन छिनत्ति वज्रो वै स्फ्यः वज्रेणैव यज्ञाद्रक्ष